प्रिय भक्तों, शरद पूर्णिमा के दिनों में आज हम आपको सुनाने जा रहे हैं श्री विष्णु अष्टकम। विष्णुं विशालारुणपद्मनेत्रं बिभान्तं मिषाम्बुजयोनिपूजितं सनातं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं पीताम्बरं भृङ्गनिभं पितामह प्रामुख्यवन्द्यं जगदादिदेवं किरीटिकेयूर्मुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृत्य कायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमत्यं मनोहरं भजे क्षीराम्बुराशेरभितं स्फुरन्तं शयानमाद्यं विहीनमव्ययं सत्सेवितं सारसनाभमुच्चै विघोषितं केशिनिषूदनं भजे भक्तार्तिहन्तारं महर्निशन्तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधार्य महाश्रयं परं परापरं पङ्कजलोचनं भजे नारायणं दावकाननानलं नतप्रियं नाम विहीनमव्ययं हर्तुं भुवो भारमनन्तविग्रहं स्वस्वीकृतक्षमावरमीडितोऽस्मि नमोऽस्तु ते नाथ वरप्रदायिन नमोऽस्तु ते केशव किङ्किरोऽस्मि नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये विष्णुस्वष्टकमिदं पुण्यं यः पठेत् भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। विष्णुं विशालारुणपद्मनेत्रं बिभान्तं मिषाम्बुजयोनिपूजितं सनातं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं पीताम्बरं भृङ्गनिभं पितामह प्रामुख्यवन्द्यं जगदादिदेवं किरीटिकेयूर्मुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृत्य कायमाद्यं
पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमत्यं मनोहरं भजे। क्षीराम्बुराशेरभितं स्फुरन्तं शयानमाद्यन् विहीनमव्ययं सत्सेवितं सारसनाभमुच्चै विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारं महर्निशन्तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवघ्नमाधार्य महाश्रयं परं परापरं पङ्कजलोचनं भजे। नारायणं दावकाननानलं नतप्रियं नाम विहीनमव्ययं हर्तुं भुवो भारमनन्तविग्रहं स्वस्वीकृतक्षमावरमीडितोऽस्मि। नमोऽस्तु ते नाथ वरप्रदायिन नमोऽस्तु ते केशव किङ्किरोऽस्मि। नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विष्णुस्वष्टकमिदं पुण्यं यः पठेत् भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। विष्णुं विशालारुणपद्मनेत्रं बिभान्तं मिषाम्बुजयोनिपूजितं सनातं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये। सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं। पीताम्बरं भृङ्गनिभं पितामह प्रामुख्यवन्द्यं जगदादिदेवं किरीटकेयूर्मुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि। भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमत्यं मनोहरं भजे। क्षीराम्बुराशेरभितं स्फुरन्तं शयानमाद्यन् विहीनमव्ययं सत्सेवितं सारसनाभमुच्चै विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारं महर्निशन्तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवघ्नमाधार्य महाश्रयं परं परापरं पङ्कजलोचनं भजे। नारायणं दावकाननानलं नतप्रियं नाम विहीनमव्ययं हर्तुं भुवो भारमनन्तविग्रहं स्वस्वीकृतक्षमावरमीडितोऽस्मि। नमोऽस्तु ते नाथ वरप्रदायिन नमोऽस्तु ते केशव किङ्किरोऽस्मि। नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विष्णुस्वष्टकमिदं पुण्यं यः पठेत् भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। विष्णुं विशालारुणपद्मनेत्रं बिभान्तं मिषाम्बुजयोनिपूजितं
सनातं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मी शमहं महान्तं कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मी शमहं महान्तं पीताम्बरं भृङ्गनिभं पितामह प्रामुख्यवन्द्यं जगदादिदेवं किरीटिकेयूर्मुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमत्यं मनोहरं भजे क्षीराम्बुराशेरभितं स्फुरन्तं शयानमाद्यन् विहीनमव्ययं सत्सेवितं सारसनाभमुच्चै विघोषितं केशिनिषूदनं भजे भक्तार्तिहन्तारं महर्निशन्तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधार्यमहाश्रयं परं परापरं पङ्कजलोचनं भजे नारायणं दावकाननानलं नतप्रियं नाम विहीनमव्ययं हर्तुं भुवो भारमनन्तविग्रहं स्वस्वीकृतक्षमावरमीडितोऽस्मि नमोऽस्तु ते नाथ वरप्रदायिन नमोऽस्तु ते केशव किङ्किरोऽस्मि नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये विष्णुस्वष्टकमिदं पुण्यं यः पठेत् भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति विष्णुं विशालारुणपद्मनेत्रं बिभान्तं मिषाम्बुजयोनिपूजितं सनातं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मी शमहं महान्तं कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मी शमहं महान्तं पीताम्बरं भृङ्गनिभं पितामह प्रामुख्यवन्द्यं जगदादिदेवं किरीटिकेयूर्मुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमत्यं मनोहरं भजे क्षीराम्बुराशेरभितं स्फुरन्तं शयानमाद्यन्
विहीनमव्ययं सत्सेवितं सारसनाभमुच्चै विघोषितं केशिनिषूदनं भजे भक्तार्तिहन्तारं महर्निशन्तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधार्य महाश्रयं परं परापरं पङ्कजलोचनं भजे नारायणं दावकाननानलं नतप्रियं नाम विहीनमव्ययं हर्तुं भुवो भारमनन्तविग्रहं स्वस्वीकृतक्षमावरमीडितोऽस्मि नमोऽस्तु ते नाथ वरप्रदायिन नमोऽस्तु ते केशव किङ्किरोऽस्मि नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये विष्णुस्वष्टकमिदं पुण्यं यः पठेत् भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति विष्णुं विशालारुणपद्मनेत्रं बिभान्तं मिषाम्बुजयोनिपूजितं सनातं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं पीताम्बरं भृङ्गनिभं पितामह प्रामुख्यवन्द्यं जगदादिदेवं किरीटिकेयूर्मुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमत्यं मनोहरं भजे क्षीराम्बुराशेरभितं स्फुरन्तं शयानमाद्यन् विहीनमव्ययं सत्सेवितं सारसनाभमुच्चै विघोषितं केशिनिषूदनं भजे भक्तार्तिहन्तारं महर्निशन्तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधार्य महाश्रयं परं परापरं पङ्कजलोचनं भजे नारायणं दावकाननानलं नतप्रियं नाम विहीनमव्ययं हर्तुं भुवो भारमनन्तविग्रहं स्वस्वीकृतक्षमावरमीडितोऽस्मि नमोऽस्तु ते नाथ वरप्रदायिन नमोऽस्तु ते केशव किङ्किरोऽस्मि नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये विष्णुस्वष्टकमिदं पुण्यं यः पठेत् भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति विष्णुं विशालारुणपद्मनेत्रं बिभान्तं मिषाम्बुजयोनिपूजितं सनातं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये
कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं पीताम्बरं भृङ्गनिभं पितामह प्रामुख्यवन्द्यं जगदादिदेवं किरीटिकेयूर्मुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृत्य कायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमत्यं मनोहरं भजे क्षीराम्बुराशेरभितं स्फुरन्तं शयानमाद्यं विहीनमव्ययं सत्सेवितं सारसनाभमुच्चै विघोषितं केशिनिषूदनं भजे भक्तार्तिहन्तारं महर्निशन्तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधार्य महाश्रयं परं परापरं पङ्कजलोचनं भजे नारायणं दावकाननानलं नतप्रियं नाम विहीनमव्ययं हर्तुं भुवो भारमनन्तविग्रहं स्वस्वीकृतक्षमावरमीडितोऽस्मि नमोऽस्तु ते नाथ वरप्रदायिन नमोऽस्तु ते केशव किङ्किरोऽस्मि नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये विष्णुस्वष्टकमिदं पुण्यं यः पठेत् भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति विष्णुं विशालारुणपद्मनेत्रं बिभान्तं मिशाम्बुजयोनिपूजितं सनातं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं पीताम्बरं भृङ्गनिभं पितामह प्रामुख्यवन्द्यं जगदादिदेवं किरीटिकेयूर्मुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृत्य कायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमत्यं मनोहरं भजे क्षीराम्बुराशेरभितं स्फुरन्तं शयानमाद्यं विहीनमव्ययं सत्सेवितं सारसनाभमुच्चै विघोषितं केशिनिषूदनं भजे भक्तार्तिहन्तारं महर्निशन्तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं
भवग्नमाधार्यमहाश्रयं परं परापरं पङ्कजलोचनं भजे। नारायणं दावकाननानलं नतप्रियं नाम विहीनमव्ययं हर्तुं भुवो भारमनन्तविग्रहं स्वस्वीकृतक्षमावरमीडितोऽस्मि। नमोऽस्तु ते नाथे वरप्रदायिन नमोऽस्तु ते केशव किङ्किरोऽस्मि। नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विष्णुस्वष्टकमिदं पुण्यं यः पठेत् भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। विष्णुं विशालारुणपद्मनेत्रं बिभान्तं मिशाम्बुजयोनिपूजितं सनातं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये। सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं। पीताम्बरं भृङ्गनिभं पितामह प्रामुख्यवन्द्यं जगदादिदेवं किरीटकेयूर्मुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि। भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमत्यं मनोहरं भजे। क्षीराम्बुराशेरभितं स्फुरन्तं शयानमाद्यं विहीनमव्ययं सत्सेवितं सारसनाभमुच्चै विघोषितं केशिनिषूदनं भजे। भक्तार्तिहन्तारं महर्निशन्तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधार्यमहाश्रयं परं परापरं पङ्कजलोचनं भजे। नारायणं दावकाननानलं नतप्रियं नाम विहीनमव्ययं हर्तुं भुवो भारमनन्तविग्रहं स्वस्वीकृतक्षमावरमीडितोऽस्मि। नमोऽस्तु ते नाथे वरप्रदायिन नमोऽस्तु ते केशव किङ्किरोऽस्मि। नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये। विष्णुस्वष्टकमिदं पुण्यं यः पठेत् भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। विष्णुं विशालारुणपद्मनेत्रं बिभान्तं मिशाम्बुजयोनिपूजितं सनातं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये। सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये। कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनुजमाद्यं नमामि लक्ष्मी शमहं महान्तं।
कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मी शमहं महान्तं पीताम्बरं भृङ्गनिभं पितामह प्रामुख्यवन्द्यं जगदादिदेवं किरीटिकेयूर्मुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमत्यं मनोहरं भजे क्षीराम्बुराशेरभितं स्फुरन्तं शयानमाद्यन् विहीनमव्ययं सत्सेवितं सारसनाभमुच्चै विघोषितं केशिनिषूदनं भजे भक्तार्तिहन्तारं महर्निशन्तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधार्य महाश्रयं परं परापरं पङ्कजलोचनं भजे नारायणं दावकाननानलं नतप्रियं नाम विहीनमव्ययं हर्तुं भुवो भारमनन्तविग्रहं स्वस्वीकृतक्षमावरमीडितोऽस्मि नमोऽस्तु ते नाथे वरप्रदायिन नमोऽस्तु ते केशव किङ्किरोऽस्मि नमोऽस्तु ते नारदपूजिताङ्घ्रे नमो नमस्त्वच्चरणं प्रपद्ये विष्णुस्वष्टकमिदं पुण्यं यः पठेत् भक्तितो नरः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति विष्णुं विशालारुणपद्मनेत्रं बिभान्तं मिशाम्बुजयोनिपूजितं सनातं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये सनातनं सन्मतिशोधितं परं पुमांसमाद्यं सततं प्रपद्ये कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मी शमहं महान्तं कल्याणदं कामफलप्रदायकं कारुण्यरूपं कलिकल्मषघ्नं कलानिधिं कामतनूजमाद्यं नमामि लक्ष्मी शमहं महान्तं पीताम्बरं भृङ्गनिभं पितामह प्रामुख्यवन्द्यं जगदादिदेवं किरीटिकेयूर्मुखे प्रशोभितं श्रीकेशवं सन्ततमानतोऽस्मि भुजङ्गतल्पं भुवनैकनाथं पुनः पुनः स्वीकृतकायमाद्यं पुरन्दराद्यैरपि वन्दितं सदा मुकुन्दमत्यं मनोहरं भजे क्षीराम्बुराशेरभितं स्फुरन्तं शयानमाद्यन् विहीनमव्ययं सत्सेवितं सारसनाभमुच्चै विघोषितं केशिनिषूदनं भजे भक्तार्तिहन्तारं महर्निशन्तं मुनीन्द्रपुष्पाञ्जलिपादपङ्कजं भवग्नमाधार्य महाश्रयं परं परापरं पङ्कजलोचनं भजे नारायणं दावकाननानलं नतप्रियं नाम विहीनमव्ययं
हर्तुं भुवो भारमनन्तविग्रहं स्वस्वीकृतक्षमावरमीडितोऽस्मि। नमोऽस्तु ते नाथ वरप्रदायिन, नमोऽस्तु ते केशव किङ्किरोऽस्मि। नमोऽस्तु ते नारदपूजिताङ्घ्रे, नमो नमस्त्वच्चरणं प्रपद्ये। विष्णुस्वष्टकमिदं पुण्यं यः पठेत् भक्तितो नरः, सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। इति श्रीनारायणगुरुविरचितं श्रीविष्णु अष्टकं सम्पूर्णम्।